हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकत्रिंशः सर्गः अथ तां रजनीं तत्र कृतार्थौ रामलक्ष्मणौ उशतुर्मुदितौ वीरौ प्रहुष्टेनान्तरात्मना प्रभातायां तु शर्वर्यां कृतपौर्वाह्निकक्रियौ विश्वामित्रम् ऋषीर्श्चान्यान् सहितावभि जग्मतुः अभिवाद्यमुनिश्रेष्ठं ज्वलन्तमिव पावकम् ऊचतुः परमोदारं वाक्यं मधुरभाषिणौ इमौ स्मा मुनिशार्दूल किंकरौ समुपागतौ आज्ञापय मुनिश्रेष्ठ शासनं करवाव किम् एवमुक्ते तयोर्वाक्ये सर्व एव महर्षयः विश्वामित्रं पुरस्कृत्य रामं वचनम् अब्रुवन् इथिलस्य नरश्रेष्ठ जनकस्य भविष्यति यज्ञः परमधर्मिष्ठः तत्र यास्यामहे वयम् त्वं चैव नरशार्दूल सहास्माभिर्गमिष्यसि अद्भुतं च धनुरत्नं तत्र त्वं द्रष्टुमर्हसि तद्धि पूर्वं नरश्रेष्ठ दत्तं सदसि दैवतैः अप्रमेय बलं घोरं मखे परम भास्वरं नास्य देवा न गन्धर्वा नासुरा न च राक्षसाः कर्तुमारोपणं शक्ता न कथञ्चन मानुषाः धनुषस्तस्य वीर्यं हि जिज्ञासन्तो महीक्षितः न शेकुरारोपयितुं राजपुत्रा महाबलाः तद्धनुर्नरशार्दूल मैथिलस्य महात्मनः तत्र द्रक्ष्यसि काकुस्थ यज्ञं च परमाद्भुतम् तद्धि यज्ञफलं तेन मैथिलेनोत्तमं धनुः याचितम् नरशार्दूल सुनाभं सर्वदैवतैः आयागभूतं नृप तेस्तस्य वेश्मनि राघव अर्चितं विविधैर्गन्धैर्धूपैश्च अगुरु गन्धिभिः एवमुक्त्वा मुनिवरः प्रस्थानम् अकरोत्
तदा सर्षि संघः सकाकुस्थ आमन्त्र्य वनदेवताः स्वस्ति वोस्तु गमिष्यामि सिद्धः सिद्धाश्रमादहम् उत्तरे जाह्नवीतीरे हिमवन्तं शिलोच्चयम् इत्युक्त्वा मुनिशार्दूलः कौशिकः स तपोधनः उत्तरां दिशमुद्दिश्य प्रस्थातुम् उपचक्रमे तं व्रजन्तं मुनिवरम् अन्वागादानुसारिणां शकटी शतमात्रं तु प्रयाणे ब्रह्मवादिनां मृगपक्षीगणाश्चैव सिद्धाश्रमनिवासिनः अनुजग्मुर्महात्मानं विश्वामित्रं तपोधनं निवर्तयामास ततः सर्षीसङ्गः सपक्षिणः ते गत्वा दूरमध्वानं लम्बमाणे दिवाकरे वासं चक्रुर्मुनिगणाः शोणाकूले समाहिताः तेस्थं गते दिनकरे स्नात्वा हुतहुताशनाः विश्वामित्रं पुरस्कृत्य निषेदुरमितौ जसः रामोऽपि सहसौमित्रिर्मुनीर्स्थानाभिपूज्य च अग्रतो निशसादाथ विश्वामित्रस्य धीमतः अथ रामो महातेज विश्वामित्रं तपोधनं पप्रच्छामुनिशार्दूलं कौतूहल समन्वितं भगवन् कोन् वयं देशः समृद्ध वनशोभितः श्रोतुमिच्छामि भद्रं ते वक्तुमर्हसि तत्त्वतः नोदितो रामवाक्येन कथयामास सुव्रतः तस्य देशस्य निखिलं ऋषिमध्ये महातपाः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकत्रिंशः सर्गः सम्पूर्णम्।